श्री श्रीमहालक्ष्मी अष्टकस्तोत्र श्री उवाचय नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमस्तु ते सर्वज्ञ सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे महालक्ष्मी नमस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्र दायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते दे, आद्यशक्ति महेश्वरी आद्यशक्तिमहेश्वरि योग योगजययोगशम्भूते महालक्ष्मी नमोऽस्तुते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते ते पद्मासनस्थिते देवि परब्रह्मस्वरूपिणि परमेशी जगन्मातन् महालक्ष्मी नमस्तु ते देवी देवि नानालङ्कारभूषिते जगत्स्थिते जगन्मात महालक्ष्मी नमस्तुते महालक्ष्म्यष्टकं स्तोत्रं यः पठे भक्तिमानरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठे नित्यं यम्य महापापविनाशनं द्विकालं यः पठे नित्यं यम्य त्रिकालं यः पठे नित्यं महाशत्रु विनाश महालक्ष्मीर्भवे नित्यं यं प्रसन्ना शुभा